धारावाहिकं गीता प्रश्नोत्तरं षष्ठोऽध्यायः। लेखकः श्रीनारदोपाध्यायः। अस्मिन् अध्याये भगवता उक्तं यत् येन केनापि साधनेन अन्तःकरणे समता आनेतव्या भवति इत्येव योगस्य लक्ष्यमपि। अनुकूलप्रतिकूलादिस्थितौ अर्थात् मानापमानसुखदुःखादिपरिस्थितौ अन्तःकरणे समभावस्य आनयनं विना ध्यानं साधयितुम् अशक्यमेव। मनुष्यः आत्मसंयमी भवेत् इति विषयम् अधिकृत्य भगवता शोकाकुलः अर्जुनः अस्मिन् अध्याये सम्यक् प्रबोधितः प्राप्यते। ततः भगवान् अवदत् एवम्। श्रीकृष्ण उवाच। अर्जुन, कर्मयोगस्य विषये इतः पूर्वं बहुधा कथितं मया। एतस्य कर्मयोगस्य मार्मिकता अवश्यं ज्ञातव्या भवता। यः मनुष्यः कर्मफलम् अर्थात् उत्पत्तिविनाशशीलान् पदार्थान् अनाश्रित्य कार्यं करोति, सः हि सन्न्यासी योगी वा आख्यायते। यः केवलम् अग्निं त्यजति अथवा केवलं क्रियां त्यजति, न सः सन्न्यासी न च योगी कथ्यते। अतः पार्थ, लोके जनाः यं सन्न्यासम् अथवा सांख्ययोगं कथयन्ति, त्वं तमेव कर्मयोगम् अवगच्छ। अर्जुन उवाच। भगवन्, योगी अथवा सन्न्यासी भवितुं चेत् तेन किं कर्तव्यम्? तेन मनसि उद्भूतं सङ्कल्पविकल्पादिकं त्यजनीयं भवति। यतोहि स्वमनसि उद्भूतस्य लौकिकविषयजन्यस्य सङ्कल्पविकल्पादिकस्य त्यागं विना न कश्चिदपि योगी भवितुम् अर्हेत् कदाचिदपि। भगवन्, योगी भवितुं चेत् मुख्यतः किं कारणं स्यात्? अर्जुन, यः योगम् आरूढम् इच्छति तादृशस्य साधकस्य कर्तव्यकर्मरूपं कार्यं हि योगारूढे कारणं भवति। एवं तस्य योगारूढस्य शान्तिः एव अथवा तस्याः शान्तेः अनुपभोगः एव परमात्मनः प्राप्तौ कारणं भवति। तस्य योगारूढस्य लक्षणं कीदृशं भवति भगवन्? यः इन्द्रियजन्येषु अर्थेषु कर्मसु च अनासक्तः, एवं यः सङ्कल्परहितः साधकः वर्तते, सः हि योगारूढः कथ्यते। तस्य लक्षणं तादृशमेव भवति अर्जुन। तर्हि मया किं कर्तव्यं भगवन्? मनुष्यमात्रं स्वयम् आत्मानम् उद्धरेत्, आत्मानं न पातयेत् कदाचिदपि। यतोहि सः स्वयमेव स्वस्य मित्रं शत्रुः च अस्ति। अतः त्वमपि आत्मानम् उद्धर अर्जुन। स्वयमेव कथं वा सः मित्रं शत्रुः च स्यात् इति स्पष्टं न अवगतं मया। कृपया तत् स्पष्टीकुरु भगवन्। तर्हि शृणु। येन स्वयम् आत्मा जितः अर्थात् येन असत्सम्बन्धः त्यक्तः, सः एव स्वयम् आत्मनः मित्रं सुहृद् वा कथ्यते। परन्तु तद्विपरीततया येन स्वयम् आत्मना आत्मा न जितः अर्थात् असत्सम्बन्धः न त्यक्तः, सः स्वयमेव स्वस्य शत्रुः आख्यायते। किं ज्ञातं वा अर्जुन? भवता उक्तं यत् आत्मनः मित्रं शत्रुः च स्वयमेव स्यात् इति। परन्तु भगवन्, स्वयमेव स्वस्य मित्रम् इति अनेन किं स्यात्? पश्य अर्जुन, यः आत्मना आत्मानं जितवान्, यः च पूर्वस्मिन् जन्मनि कृतयोः अर्थात् प्रारब्धवशात् प्राप्तयोः
अनुकूलप्रतिकूलयोः एवं सम्प्रति क्रियमाणकर्मणां सफलता-विफलतयोः तथा परकृत्योः मानापमानयोः च इति सर्वासु परिस्थितिषु निर्विकारः तिष्ठति, सः परमात्मानं प्राप्नोति। अर्थात् तस्य मनुष्यजन्मनः लक्ष्यं सिद्धं भवति इति कारणतः तादृशः मनुष्यः स्वयम् आत्मनः मित्रं स्यात् इति कथितं मया। भगवन् यः परमात्मानं प्राप्तवान् तस्य लक्षणं कीदृशं भवति? यः ज्ञानविज्ञानाभ्यां सदा तृप्तः, यस्य च इन्द्रियाणाम् उपरि पूर्णतः आधिपत्यं स्यात्, सः सर्वासु परिस्थितिषु निर्विकारत्वेन स्थातुम् अर्हति। मृत्, लोष्टं, प्रस्तरः, स्वर्णम् इत्यादिषु यस्य सदा समबुद्धिः भवति, सः समभावयुक्तः योगी कथ्यते। तस्य समबुद्धिः न केवलं मृत्स्वर्णादिषु हि स्यात्, अपि तु सुहृत्, मित्रं, शत्रुः, उदासीनः, मध्यस्थः, द्वेष्टा, बन्धुः, साधुः, पापी इत्यादिषु समस्तप्राणिषु तस्य समबुद्धिः समदृष्टिः वा भवति। एतादृशः समतायुक्तः मनुष्यः हि लोके सर्वश्रेष्ठः महत्तमः वा आख्यायते। एतादृशी समबुद्धिः केवलेन कर्मयोगेन हि सम्भवति उत अन्यसाधना अपि अपेक्षते? कर्मयोगात् अतिरिच्य ध्यानयोगादपि सा समबुद्धिः सम्भवति। अतः सः ध्यानयोगः कथं सिद्ध्यति इति विषये ब्रवीमि, सावधानं शृणु अर्जुन। यः ध्यानसाधनं कर्तुमिच्छति स भोगबुद्धिं सङ्ग्रहं च त्यक्त्वा कामनारहितः सन् शरीरम् अन्तःकरणं च वशीकृत्य एकाकितया एकान्ते च स्थितः सन् स्वकीयं मनः सततं परमात्मनि नियोजयेत्, लीनं वा कुर्यात्। मनः परमात्मनि आवेशितुं किं कर्तव्यं ध्यानयोगिना? अर्थात् तदर्थं कीदृशं साधनं स्यात् भगवन्? यः ध्यानमाध्यमेन परमात्मानं प्राप्तुमिच्छति सः आदौ शुद्धस्थाने क्रमशः कुशं, मृगचर्म, पवित्रवस्त्रं च आच्छादयेत्। तद् आसनं न अत्युच्चं न वा अतिनीचं भवेत्, कम्पनरहितं स्थिरं च भवेत्। ततः तेन किं करणीयं भगवन्? ततः सः ध्यानसाधकः तस्मिन् आसने सुखासनेन उपविश्य चित्तेन्द्रियाणां गतिक्रियाचपलादिकं वशीकुर्वन् मनः एकाग्रं कृत्वा अन्तःकरणस्य शुद्ध्यर्थं ध्यानयोगस्य अभ्यासं कुर्यात्। केन प्रकारेण तस्मिन् आसने सः ध्यानसाधकः उपविशेत् भगवन्? देहं, ग्रीवां, शिरः च समम् अचलं च विधाय इतस्ततः न अवलोकयन् केवलं स्वनासिकायाः अग्रभागं पश्यन् सुस्थिरः भूत्वा सः उपविशेत्। त्वया उक्तं यत् ध्यानार्थं स्थिरः भूत्वा साधकः उपविशेत् इति, एतत्तु सम्यगेव, परन्तु केन भावेन सः उपविशेत् भगवन्? अर्जुन, यस्य अन्तःकरणं रागद्वेषादिद्वन्द्वैः रहितं स्यात् सः स्वयं भयरहितः सन् ब्रह्मचर्यव्रतम् आचरति। एतादृशः सततं सावधानयुक्तः ध्यानयोगी स्वकीयं मनः संसारात् निवर्त्य मयि एव स्थिरीकुर्वन् मत्परायणः च सन् ध्यानार्थम् उपविशेत्। तथा उपवेशनात् फलं किं स्यात् भगवन्?
एवं स्वकीयं मनः मयि आविशन् स्वान्तःकरणं वशीकुर्वन् च यः ध्यानयोगी स्यात् सः मयि विद्यमानां निर्वाणयुतां परमां शान्तिम् आप्नोति। परन्तु भगवन्, एतादृशाः ध्यानपरायणाः बहवः योगिनः लोके अवलोक्यन्ते, तथापि कस्मात् कारणाद् वा तेषां ध्यानयोगः सिद्धः न भवति? हे पार्थ, यः अधिकं भोजनं करोति, यः भोजनं हि त्यजति, एवं यः अधिकां निद्रां स्वीकरोति, यः च निद्रां हि त्यजति, इत्येतादृशानां कृते ध्यानयोगः न कदापि सिद्ध्यति। तर्हि योगोऽयं कस्य सिद्धः भवति भगवन्? पार्थ, यस्य आहारविहारौ उपयुक्तौ समुचितौ वा भवतः, यस्य कर्मसु चेष्टा यथोचिता भवति, यस्य शयनं जागरणं च यथोचिते भवतः, तस्यैव अयं दुःखनाशकः ध्यानयोगः सिद्धः भवति। भगवन्, दुःखनाशकः योगः इत्युक्ते किं? सः कदा सिद्ध्यति? संसारदुःखसागरात् यः विमुक्तिं दद्यात् सः दुःखनाशकः योगः कथ्यते। यदा यस्य विनियतं मनः स्वकीये स्वरूपे तिष्ठति, ध्यानयोगी स्वयं च संसारात् विमुखः भवति, अर्थात् स्वस्य कृते स्वयं कस्यापि वस्तुपदार्थादिकस्य अपेक्षाम् आवश्यकतां वा न मन्यते। एतादृशः मत्परायणः साधकः हि योगी उच्यते। तस्यैव ध्यानयोगः अपि सिद्धः भवति। तादृशस्य ध्यानयोगिनः चित्तस्य अवस्था का भवति भगवन्? अर्जुन, यथा वायुस्पन्दनरहिते स्थाने स्थिता दीपशिखा दीपज्योतिः वा किञ्चिन्मात्रमपि चलायमानं न भवति, स्थिरतया वा तिष्ठति, तथैव ध्यानं कुर्वतः योगिनः चित्तमपि अचञ्चलं सुस्थिरं वा भवति। तस्य चित्तस्य स्थितिः परमात्मनि एव निरन्तरं भवति। ध्यानिनः चित्तस्य एतादृश्याम् अवस्थायां सत्यां का प्रतिक्रिया भवति भगवन्? ध्यानपरायणस्य योगिनः अभ्यासात् निरुद्धं चित्तं समाधिसुखादपि उपरमतिं प्राप्नोति। तत्समये सः योगी आत्मनि आत्मानं पश्यन् आत्मनि एव तुष्यति। स्वात्मनि सन्तुष्टः भवति इत्युक्ते भगवन्? सः ध्यानयोगी सीमारहितम् इन्द्रियातीतं बुद्ध्या ग्राह्यम्, अर्थात् सात्विक राजसिक तामसिक सुखेभ्यः भिन्नम् एतेभ्यः सुखेभ्यः अतीतं वा दिव्यसुखम् अनुभवति। एतादृशे वास्तविके दिव्यसुखे स्थितः योगी स्वस्वरूपात् न कदापि विचलितः भवति। तस्य कारणं तु एतदेव यत् सः यस्यां स्थितौ स्थितः भवति तत्र सुखस्य न्यूनता न विद्यते इत्यतः बाह्यकं दुःखं तत्र प्रवेष्टुं नार्हति। सः केन हेतुना स्वस्वरूपात् विचलितः न भवति भगवन्? पार्थ, सः योगी यं लाभम् अनुभवति तस्माल्लाभात् अधिकं न अन्यं कञ्चनापि लाभं मन्यते। एवमेव यस्मिन् सुखे सः स्थितः भवति सः महता दुःखेन अपि न कदापि विचाल्यते। भगवन्, एतादृशं विलक्षणं सुखं प्राप्तुं चेत् मया किं करणीयम्?
हे कुन्तीनन्दन, शृणु, यस्मिन् दुःखसंयोगस्य एव वियोगः अस्ति, अर्थात् यत्र संसारस्य सर्वतोभावेन सम्बन्धविच्छेदः अस्ति, तत्रैव तत् परमं सुखं विद्यते। तद्धि योगनाम्ना विद्धि, तत् प्राप्त्यर्थञ्च त्वं प्रयत्नं कुरुष्व। यतो हि एतादृशः योगः निर्विण्णचेतसा मनुष्येण निश्चयपूर्वकं प्राप्तव्यः। ध्यानयोगी यं योगं प्राप्नोति तस्य योगस्य प्राप्ते अन्यः अपि कश्चन उपायः अस्ति किं भगवन्? आम्, अवश्यमस्ति अन्यः उपायः अपि। तच्चेत् निर्गुणनिराकारस्य ध्यानम् अस्ति। मनसि उद्भूतान् सङ्कल्पजान् सर्वान् कामान् सर्वथा परित्यज्य मनसा एव सर्वेन्द्रियसमूहं सर्वतः अपाकृत्य धृतियुक्त्या बुद्ध्या शनैः संसारात् उपरमेत् सर्वत्र व्यापके परमात्मनि मनः संयुज्य सः साधकः पुनः न किमपि चिन्तयेत्। भगवन्, ध्यानकाले स्वाभाविकतया हि मनः अन्यत्र विचरति। एवं स्थितौ किं कर्तव्यम्? तदर्थं तु नित्याभ्यासः कर्तव्यः अर्जुन। एतद् अस्थिरं चञ्चलं च मनः यत्र यत्र गच्छति ततस्ततः नियम्य परमात्मनि एव नियोजनीयं ध्यानसाधकेन। एवं नियोजनेन किं भवति भगवन्? सः साधकः यदि एवं परमात्मनि एव मनः नियोजयति तर्हि सः रजोगुणवृत्तिरहितः शान्तचित्तः ब्रह्मणि स्थितः च भवति। एतादृशः ध्यानी उत्तमं सात्विकं च सुखं लभते। भगवन्, ध्यानविषये त्वया बहुधा उक्तम्। एतदपि कृपया कथय यत् आत्मस्वरूपस्य ध्यानं कुर्वन् योगी संसारं कथं पश्यति? सः ध्यानपरायणः योगी तु स्वकीयम् आत्मानं सर्वेषु प्राणिषु स्थितं पश्यति। एवमेव सर्वान् प्राणिनः चेत् स्वात्मनि एव पश्यति। इत्यस्मात् कारणात् हि सः समदर्शी कथ्यते। यः तव सगुणसाकाररूपं ध्यायति सः चेत् संसारं कया दृष्ट्या पश्यति? सः ध्यानयोगी मामेव सर्वत्र पश्यति। एनम् अखिलसंसारं च मयि एव पश्यति। तस्मादेव तस्य कृते नाहम् अदृश्यः स्याम् कदापि, न वा सः मत्कृते अदृश्यः स्यात्। तत् कथं भगवन्? यः समस्तभूतेषु स्थितं माम् एकनिष्ठया भजति सः संसारे यथोचितं व्यवहारकार्यादिकं कुर्वन्नपि निरन्तरं मयि एव तिष्ठति। अतः अहं सः च परस्परं कथं वा अदृश्यौ भवितुम् अर्हावः? नैव तत् कदापि सम्भवति। भगवन्, यः तव निर्गुणनिराकारयुतं स्वरूपं ध्यायति सः एतं संसारं कया दृष्ट्या पश्यति? यः योगी सम्पूर्णभूतेषु आत्मवत् समं पश्यति, सुखदुःखादिकमपि संसारे सर्वेषु प्राणिषु समम् अनुभवति, पश्यति वा, सः हि परमः श्रेष्ठः मन्यते। हे मधुसूदन, समताप्राप्त्यर्थं यः ध्यानयोगः अधुना भवता वर्णितः मनसः चञ्चलत्वात् तस्मिन् ध्यानयोगे मनः स्थिरीकर्तुम् अहं काठिन्यम् अनुभवामि। यतो हि मनः अतीव चञ्चलं प्रमथनशीलं बलवत् हठि च वर्तते। अतः तस्य निग्रहणं
वायुवत् अतिकठिनं मन्ये। तत् निगृहीतुं शक्यं वा प्रभो? त्वया यथोचितं हि चिन्तितम् अर्जुन। अवश्यमपि एतत् मनः अतीव चञ्चलमस्ति। तस्य निग्रहः न सामान्यविषयः, अत्यन्तं दुष्करः एव। परन्तु हे पार्थ, अभ्यासेन वैराग्येण च एतन्मनः वशीकर्तुं शक्यम्। अतः यस्य मनः स्ववशे न स्यात् तस्य कृते अयं योगः दुष्प्राप्यः एव भवति। परन्तु यस्य मनः स्ववशे स्यात् तस्य प्रयत्नशीलस्य पुरुषस्य साधनद्वारा योगप्राप्तिः सुकरा भवति इति मे मतिः। कस्यचन साधकस्य साधने तु श्रद्धा वर्तते, परन्तु तस्य प्रयत्नः शिथिलः स्यात्। एतादृशस्य साधकस्य अन्तकाले साधनस्थितिः यदा न भवेत् तदा सः योगसिद्धिम् अप्राप्य कां गतिं प्राप्नुयात् भगवन्? सः संसाराश्रयेण रहितः परमात्मप्राप्तिमार्गे विचलितः भूत्वा उभयतः भ्रष्टः तु न भवेत्, उत सः साधकः छिन्नभिन्नमेघः इव नष्टः भवेत्? एषः मे सन्देहं निवारय भगवन्, यतोहि मत्सन्देहं निवारयितुं भवानेव समर्थः असि, नान्यः कोऽपि। हे पार्थ, चिन्ता मास्तु तव। तादृशस्य साधकस्य इह परत्र च न क्वापि पतनं भवति। यतोहि हे तात, कल्याणकृत् कश्चन साधकः न कदापि दुर्गतिं गच्छति। भगवन्, त्वया कथितं यत् कल्याणकृत् कश्चिदपि साधकः दुर्गतिं न गच्छतीति, तर्हि सः क्व गच्छति? आम्, शृणु। यस्य साधकस्य अन्तर्मनसि लौकिकसुखस्य अपेक्षा अवशिष्टा स्यात्, तादृशः योगभ्रष्टसाधकः पुण्यप्रदान् स्वर्गादिलोकान् गच्छति। तत्र सः बहूनि वर्षाणि यावत् स्थित्वा सुखभोगम् आस्वाद्य च पुनः मृत्युलोकं समागत्य शुचीनां श्रीमतां गृहे जन्म लभते। परन्तु यस्य साधकस्य अन्तःकरणे सांसारिकी सुखवासना न विद्यते, अर्थात् सः सांसारिकसुखात् विरक्तः स्यात्, परं यदि सः अन्तकाले केनापि विशिष्टेन कारणेन योगभ्रष्टः भवति, तर्हि सः मृत्योरनन्तरं स्वर्गादिलोकान् अगत्वा तत्त्वज्ञयोगिनां कुले जायते। एतादृशं जन्म अस्मिन् जगति दुर्लभतरं कथ्यते। भगवन्, तत्त्वज्ञानिनां कुले जन्मलाभेन किं भवति? हे कुन्तिपुत्र अर्जुन, योगिकुले लब्धजन्म सः साधकः पूर्वजन्मार्जितं साधनम् अनायासेन हि प्राप्नोति। तस्मात् सः साधनसिद्ध्यर्थं ततोपि तत्परतया प्रयतते। योगिनां कुले जन्मना किं स्यात् इति ज्ञातम्। भगवन्, एतदपि कथय यत् यदि शुचीनां श्रीमतां गृहे तेन साधकेन जन्म लभ्यते, तर्हि ततः तस्य किं स्यात्? तादृशे पुण्यकुले लब्धजन्म योगभ्रष्टः भोगपरवशोऽपि सः पूर्वजन्मकृतेन अभ्यासेन परमात्मनि आकृष्यते। भगवन्, पूर्वाभ्यासस्य सः कीदृशः प्रभावः स्यात्, येन च साधकः सहसा साधने आकृष्यते? अहो तात, योगस्य जिज्ञासुः
अपि यदा वेदोक्तानि सकामकर्मफलानि अतिक्रामति, एवं स्थिते सः योगभ्रष्टः साधकः तु साधने आरूढः एव वर्तते नु। तस्य विषये पुनः किं वा वक्तव्यम् अत्र? अलं तेन। तर्हि भगवन् परमात्मनि आकर्षणेन साधकस्य किं भवति? परमात्मनि आकृष्टवान् साधकः तत्परतया इतोपि सम्यक् साधनं करोति। ततः सर्वपापरहितः भवति। तस्य अनेकजन्मनां संशुद्धिर्जायते। अन्ते सः परां गतिम् अर्थात् परमात्मानम् अधिगच्छति। परमात्मानं प्राप्तवतः योगिनः कः महिमा भगवन्? तादृशः पुरुषः सकामयुक्तः तपस्वी ज्ञानी कर्मी इत्यादीनां श्रेष्ठः स्यात् इति मे मतम्। अतः अर्जुन, त्वमपि योगी भव। योगिनामपि कश्चन श्रेष्ठः स्याद्वा भगवन्? यः योगी अन्तःकरणेन मय्येव तल्लीनः भवति, यः प्रेमश्रद्धापूर्वकं मां भजति, तादृशः मद्भक्तः सर्वेषां योगिनाम् अत्युत्तमः इति मन्येऽहम् इति श्रीमद्भगवद्गीता मूलग्रन्थम् आधारीकृत्य सज्जीकृते श्रीकृष्णार्जुनयोः संवादरूपे गीताप्रश्नोत्तरेऽस्मिन् आत्मसंयमयोगो नाम षष्ठोऽध्यायः सम्पूर्णः। श्रीकृष्णार्पणमस्तु।